तस्यते ते तस्य तस्यते पवित्रपते पवित्रपते ते तस्य तस्यते पवित्रपते ते पवित्रपते पवित्रपते ते ते पवित्रपते पवित्रेण पवित्रेण पवित्रपते ते ते पवित्रपते पवित्रेण पवित्रपते पवित्रेण पवित्रेण पवित्रपते पवित्रपते पवित्रेण यस्मै यस्मै पवित्रेण पवित्रपते पवित्रेण यस्मै पवित्रपतयति पवित्रपते पवित्रेण यस्मै यस्मै पवित्रेण पवित्रेण यस्मै कङ्कं यस्मै पवित्रेण पवित्रेण यस्मै कं यस्मै कङ्कं यस्मै यस्मैकं पुने पुनेकं यस्मै यस्मैकं पुने कं पुने पुनेकं कं पुने तत्तत् पुनेकं कं पुने तत् पुने तत्तत् पुने पुने तच्छकेयकं सकेयं तत् पुने पुने तच्छकेयं तच्छकेयकं सकेयं तत्तच्छकेयमिति सकेयं तत्तच्छकेयमिति सकेयमितीति सकेयकं सकेयमित्याह आहेति सकेयकं सकेयमित्याह इत्याहेति इत्याहाजिडमाजिडमाहेति इत्याहाजिडम् आहाजिडमाजिडमाह आजिडमेवैवाजिडमाह आजिडमेव आजिडमेवैवाजिडमाजिडमेवैतामैतामेवाजिडमाजिडमेवैता आशिषमित्याह शिषम् एवैतामैतामेवैवैतामैतामेवैवैतामायेतामैतामेतामाशास्ते आशास्ते शास्त आशास्ते शास्त इति शास्ते वर्णा धर्मपतिना एतदेव सर्वं भवति सविता त्वा प्रसवाडागं सुवतामिति हस्तं गृह्णाति प्रसूत्यै ये देवा देवसुवस्थेत्याः यथा यजुरेवैतते महते क्षत्राय महत आधिपत्याय महते जाणराज्याजेत्याः आशिषमेवैतामाशास्ते येषो भरता राजासो भोऽस्माकं ब्राह्मणानागं राजेत्याः तस्मात् सोमराजानो ब्राह्मणाः प्रजित्यं नाम राज्यमधा